ॐ श्रीगणेशाय नमः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः।